गङ्गातरङ्गकमनीय जटाकलापम् गौरी निरन्तर विभूषित वामभागम् नारायण प्रियमनङ्ग मदापहारम् वाराणसीपुरपतिम् भज विश्वनाथम् वाचामगोचरमनेक गुणस्वरूपम् वागीश विष्णुसुरसेवित पादपीठम् वामेन विग्रहवरेण कळत्रवन्तम् वाराणसीपुरपतिम् भज विश्वनाथम् भूताधिपं भुजगभूषण भूषिताङ्गम् व्याघ्राजिनाम्बरधरम् जटिलं त्रिनेत्रम् पाशाङ्कुशाभयवरप्रद शूलपाणिम् वाराणसीपुरपतिम् भज विश्वनाथम् सीतां सुशोभित किरीटविराजमानम् भालेक्षणानल विशोषित पञ्चबाणम् नागाधिपारचित भासुर कर्णपूरम् वाराणसीपुरपतिम् भज विश्वनाथम् पञ्चाननं दुरितमत्तमतङ्गजानाम् नागान्तकं दनुजपुङ्गवपन्नगानाम् दावानलं मरणशोकजराटवीनाम् वाराणसीपुरपतिम् भज विश्वनाथम् तेजोमयं सगुणनिर्गुणमद्वितीयम् आनन्दकन्दमपराजितमप्रमेयम् नागात्मकं सकलनिष्कळमात्मरूपम् वाराणसीपुरपतिम् भज विश्वनाथम् आशां विहाय परिहृत्य परस्य निन्दाम् पापे रतिं च सुनिवार्य मनस्समाधौ आदाय हृत्कमलमज्जगतं परेशम् वाराणसीपुरपतिम् भज विश्वनाथम् रागादिदोषरहितस्वजनानुरागम् वैराग्यशान्तिनिलयम् गिरिजासहायम् माधुर्यधैर्यसुभगम् गरलाभिरामम् वाराणसीपुरपतिम् भज विश्वनाथम् वाराणसीपुरपते स्तवनं शिवस्य व्यासोक्तमष्टकमिदम् पठिता मनुष्या विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिम् सम्प्राप्य देहविलये लभते च मोक्षम् विश्वनाथाष्टकमिदम् यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते।
गङ्गातरङ्गकमनीय जटाकलापम् गौरी निरन्तर विभूषित वामभागम् नारायण प्रियमनङ्ग मदापहारम् वाराणसीपुरपतिम् भज विश्वनाथम् वाचामगोचरमनेक गुणस्वरूपम् वागीश विष्णुसुरसेवित पादपीठम् वामेन विग्रहवरेण कळत्रवन्तम् वाराणसीपुरपतिम् भज विश्वनाथम् भूताधिपम् भुजगभूषण भूषिताङ्गम् व्याघ्राजिनाम्बरधरम् जटिलम् त्रिनेत्रम् पाशाङ्कुशाभयवरप्रद शूलपाणिम् वाराणसीपुरपतिम् भज विश्वनाथम् सीतां सुशोभित किरीटविराजमानम् भालेक्षणानल विशोषित पञ्चबाणम् नागाधिपारचित भासुर कर्णपूरम् वाराणसीपुरपतिम् भज विश्वनाथम् पञ्चाननं दुरितमत्तमतङ्गजानाम् नागान्तकं दनुजपुङ्गवपन्नगानाम् दावानलं मरणशोकजराटवीनाम् वाराणसीपुरपतिम् भज विश्वनाथम् तेजोमयं सगुणनिर्गुणमद्वितीयम् आनन्दकन्दमपराजितमप्रमेयम् नागात्मकं सकलनिष्कळमात्मरूपम् वाराणसीपुरपतिम् भज विश्वनाथम् आशां विहाय परिहृत्य परस्य निन्दाम् पापे रतिं च सुनिवार्य मनस्समाधौ आदाय हृत्कमलमज्जगतं परेशम् वाराणसीपुरपतिम् भज विश्वनाथम् रागादिदोषरहितस्वजनानुरागम् वैराग्यशान्तिनिलयम् गिरिजासहायम् माधुर्यधैर्यसुभगम् गरलाभिरामम् वाराणसीपुरपतिम् भज विश्वनाथम् वाराणसीपुरपते स्तवनं शिवस्य व्यासोक्तमष्टकमिदम् पठिता मनुष्या विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिम् सम्प्राप्य देहविलये लभते च मोक्षम् विश्वनाथाष्टकमिदं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते।